ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तेकाग्रीं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कहलाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां माताङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालाम्। ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपरोगमाः चतुरङ्गबलोपेता ययोरभ्युद्यतायुधाः ददृशुस्ते ततो देवी मिषधासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातु मुद्यमं चक्रुरुद्यताः आकृष्टचापाशिधरास्तथान्येतत्समीपगाः ततः कोपं चकारोच्चे रम्भिका तानरीन् प्रति कोपेन चास्यावदनं मषीवर्णमभूत्तदा भ्रुकुटिकुटिलास्तस्या ललाटफलकादृतं काली करालवदना विनिष्क्रान्ताशिपाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपी चर्मपरिधाना शुष्कमासातिभैरवा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलं पार्ष्णिग्राहाङ्कुशग्राही योधघण्टासमन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगे रथं सारथिना सह निक्षिप्य वक्त्रे दशनेश्चर्वयन्त्यतिभैरवम् एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमूरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राहरुषा दशनेर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्दा भक्षयच्चान्या नन्याश्चाताडयत्तथा अशीना निहिता केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डोऽभिरुद्राव तां कालीमतिभीषणां सरवर्षैर्महाभीमेर्भीमाक्षीं तां महासुरः छादयामास चक्रेश्च मुण्डः क्षिप्तेः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभूर्यथार्कबिम्बानि सुबहोनि घनोदरं ततो जहासातिरुषा भीमं भैरवनादिनी काली करालवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनाशिनाच्छिनत् अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितं तमप्यपातयद्भूमौ सा खड्गाभिहतं वृषा अत शेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाटहास मिश्रमभ्येत्य चण्डिकां मया तवात्रोपहरतौ चण्डमुण्डो महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि। ऋषिरुवाच तावानीतो ततो दृष्टा चण्डमुण्डो महासुरो उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यति। ओम।